सुप्रभातम्। तर्कभाषा कक्षां प्रति सर्वेषां हार्दं स्वागतम्। मङ्गलश्लोकं पठामः। बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयैषा। यः वयम् अभावप्रमाणं पृथगस्ति न वा इति चर्चां वयं दृष्टवन्तः। तस्मात् पूर्वम् अर्थापत्तिः प्रमाणं नास्ति इति नैयायिकैः निरूपितम्। तत्र काचित् पङ्क्तिरस्ति मध्ये, तच्च प्रत्यभिज्ञादिभ्यो भिन्नम् इति। यः प्रत्यभिज्ञा इति पदस्य विषये व्याख्यानं न कृतम्। प्रत्यभिज्ञायाः एतद् लक्षणमस्ति नैयायिकानां दृष्ट्या। परत्र पूर्वदृष्टावभासः प्रत्यभिज्ञा इति नैयायिकाः वदन्ति। तस्य उदाहरणमस्ति सोऽयं देवदत्तः इति। काश्यां पूर्वं देवदत्तः दृष्टः आसीत्। इदानीम् अन्यस्मिन् स्थले अयोध्यायां सः एव देवदत्तः दृश्यते अस्माभिः। काश्यां यः पूर्वं देवदत्तः दृष्टः सः एव अयं देवदत्तः इदानीं पुरतः दृश्यमानः इति यत् ज्ञानं जायते सोऽयं देवदत्तः इति। तादृशस्य ज्ञानस्य प्रत्यभिज्ञा इति नैयायिकाः वदन्ति। परत्र पूर्वदृष्ट अवभासः। परत्र नाम पुरतः विद्यमाने देवदत्ते पूर्वदृष्ट अवभासः। पूर्वं यद् दृष्टमासीत्, पूर्वं यः काश्यां दृष्टः देवदत्तः, पूर्वं यद् दृष्टमासीत् तस्य अवभासः यः भवति सः एतदेव प्रत्यभिज्ञा इति उच्यते। इदानीं पुरतः देवदत्तः दृश्यमानः अस्ति, प्रत्यक्षज्ञानं प्राप्यमानमस्ति, किन्तु सः पूर्वं कुत्रचित् दृष्टः आसीत्। पूर्वं दृष्टः यः सः एव अयम् इति यत् ज्ञानं जायते तदेव प्रत्यभिज्ञा इति उच्यते। एषा एव प्रत्यभिज्ञा इति उच्यते। अर्थापत्तिः पृथक् प्रमाणं न इति नैयायिकाः उक्तवन्तः। तदनन्तरम् अभावः अपि पृथक् प्रमाणं नास्ति इति निरूपितम्। प्रत्यक्षेणैव अभावग्रहणं भवति, अतः अभावः इति पृथक् प्रमाणं नास्ति इति उक्तम्। तदनन्तरं सः कथयति, ननु इन्द्रियाणि सम्बद्धार्थग्राहकाणि तथा इन्द्रियाणि वस्तुप्राप्य प्रकाशकारेणि ज्ञानकारणत्वात् आलोकवत्। यद्वा चक्षुश्रोत्रे वस्तुप्राप्य प्रकाशकारीणि बहिरिन्द्रियत्वात् त्वगादिवत्। त्वगादीनां तु प्राप्यकारित्वम् उभयवादि सिद्धमेव। न च इन्द्रिय अभावयोः सम्बन्धोऽस्ति, संयोगसमवायोः सम्बन्धो न च तौ तयोः स्तः। द्रव्ययोरेव संयोगः इति नियमात्। अभावस्य च द्रव्यत्वाभावात् अयुतसिद्धत्वाभावात् न समवायोऽपि। तत्र मीमांसकानाम् आक्षेपः आरभ्यते। एतावता तेषाम् आक्षेपः न समाप्यते। अत्र आङ्ग्ले वैद्ये भवन्तः द्रष्टुं शक्नुवन्ति 70 इति पर्यन्तं, नाम इतोपि बहवः विषयाः सन्ति तेषाम् आक्षेपविषयाः। तावत्पर्यन्तं तेषाम् एषः पूर्वपक्षः एव। पुनः एकवारं पठामि। ननु इन्द्रियाणि सम्बद्धार्थग्राहकाणि तथा हि इन्द्रियाणि वस्तुप्राप्य प्रकाशकारेणि ज्ञानकारणत्वात् आलोकवत्। यद्वा चक्षुश्रोत्रे वस्तुप्राप्य प्रकाशकारीणि बहिरिन्द्रियत्वात् त्वगादिवत्। त्वगादीनां तु प्राप्यकारित्वम् उभयवादि सिद्धमेव।
न च इन्द्रिय अभावयोः सम्बन्धोऽस्ति संयोगसमवायोः सम्बन्धो न च तौ तयोः स्तः द्रव्ययोरेव संयोगः इति नियमात् अभावस्य च द्रव्यत्व अभावात् अयुतसिद्धत्वाभावात् न समवायोऽपि। इतोपि ते वदन्ति विशेषणविशेष्यभावश्च सम्बन्ध एव न भवति भिन्न उभयाश्रित एकत्व अभावात् सम्बन्धो हि सम्बन्धिभ्यां भिन्नो भवति तदाश्रितश्च एकश्च यथा भेरीदण्डयोः संयोगः स हि भेरीदण्डाभ्यां भिन्नः तदुभयाश्रितश्च एकश्च न च विशेष्यभावस्तथा तथा हि दण्डपुरुषयोः विशेषणविशेष्यभावः न ताभ्यां भिद्यते न हि दण्डस्य विशेषणत्वम् अर्थान्तरम् नापि पुरुषस्य विशेष्यत्वम् अपि तु स्वरूपमेव अभावस्यापि विशेषणत्वात् विशेष्यत्वाच्च न च अभावे कस्यचित् पदार्थस्य द्रव्याद्यन्यतमत्वस्य सम्बन्धः तस्मात् भावस्य स्वोपरक्त बुद्धिजनकत्वं यत् स्वरूपं तदेव विशेषणत्वं न तु तदर्थान्तरम् एवं व्यापकत्व कारणत्वादयोऽपि ऊह्याः स्वप्रतिबद्ध बुद्धिजनकत्व स्वरूपमेव व्यापकत्वम् अग्न्यादीनां कारणत्वमपि कार्यानुकृत अन्वय व्यतिरेक स्वरूपमेव तन्त्वादीनां न तु अर्थान्तरम् अभावस्यापि व्यापकत्वात् कारणत्वात् च न हि अभावे सामान्यादि संभवः तदेवं विशेषणविशेष्यभावः न विशेषणविशेष्यस्वरूपाभ्यां भिन्नः नापि उभयाश्रितः विशेषणे विशेषणभावमात्रस्य सत्त्वात् विशेष्यभावस्य अभावात् विशेष्ये च विशेष्यभावमात्रस्य सत्त्वात् विशेषणभावस्य अभावात् नापि एकः विशेषणञ्च विशेष्यञ्च तयोः भावः इति द्वन्द्वात्परं श्रूयमाणः भावशब्दः प्रत्येकम् अभिसम्बध्यते तथा च विशेषणभावः विशेष्यभावश्चेति द्वावेतौ एकश्च हि सम्बन्धः तस्मात् विशेषणविशेष्यभावः न सम्बन्धः एवं व्याप्यव्यापकभावादयोऽपि सम्बन्धशब्दप्रयोगस्तु उभयनिरूपणीयत्वसाधर्म्येण उपचारात् तथा च असम्बद्धस्य अभावस्य इन्द्रियेण ग्रहणं न सम्भवति इति एतावत्पर्यन्तमपि मीमांसकानां पूर्वपक्षः एव तत्र सिद्धान्तः नैयायिकेन सरलतया उच्यते सत्यं भावावच्छिन्नत्वात् व्याप्तेः भावं प्रकाशयति इन्द्रियं प्राप्तमेव प्रकाशयति न तु अभावमपि अभावं प्रकाशयति इन्द्रियं विशेषणविशेष्यभावमुखेन एव इति सिद्धान्तः असम्बद्ध अभावग्रहे अतिप्रसङ्गदोषस्तु विशेषणतया एव निरस्तः समश्च परमते इति नैयायिकानां सिद्धान्तः समाधानञ्च तत्र मीमांसकानां पूर्वपक्षः एवम् आरब्धः ननु इन्द्रियाणि सम्बन्धार्थग्राहकाणि तथा हि इति मीमांसकाः वदन्ति इन्द्रियाणि सम्बन्ध अर्थग्राहकाणि इन्द्रियाणि यानि भवन्ति तैः सम्बद्धाः ये अर्थाः तान् ग्राहयन्ति तथा हि कथम् इति मीमांसकाः निरूपयन्ति इन्द्रियाणि वस्तु प्राप्य प्रकाशकारिणि ज्ञानकारणत्वात् आलोकवत् अत्र अनुमानं तैः क्रियते इन्द्रियाणि वस्तु प्राप्य प्रकाशकारिणि ज्ञानकारणत्वात् आलोकवत् इति अनुमानस्वरूपम् अत्र पक्षः कः इन्द्रियाणि इति पक्षः वस्तु प्राप्य प्रकाशकारिणि इति साध्यनिर्देशः
साध्यं किमत्र वस्तु प्राप्य प्रकाशकारित्वं साध्यं। हेतुः ज्ञानकारणत्वं। हेतुनिर्देशः कथं कृतः? ज्ञानकारणत्वात् इति निर्देशः कृतः। उदाहरणं आलोकवत्। आलोकः इति उदाहरणम्। आलोकः इत्यस्य प्रकाशः इत्यर्थः। यथा प्रकाशः किञ्चन वस्तु प्राप्य अस्माकं कृते ज्ञानं जनयति, तथैव इन्द्रियाणि अपि वस्तु प्राप्य प्रकाशकारिणी इति मीमांसकाः वदन्ति। इन्द्रियाणि यानि भवन्ति वस्तु प्राप्य, पुरतः कश्चित् पदार्थः अस्ति, घटः वा पटः वा, इन्द्रियाणि चक्षुरिन्द्रियं वस्तु प्राप्य तं घटं प्राप्य प्रकाशकारिणी घटज्ञानं जनयन्ति अथवा पटज्ञानं जनयन्ति। किमर्थमेवं? ज्ञानकारणत्वात्। इन्द्रियाणि ज्ञानकारणानि सन्ति, अतः ते वस्तु प्राप्य प्रकाशकारिणी ज्ञानं जनयन्ति। कथम् एवम् उच्यते? किम् उदाहरणम्? आलोकवत्, प्रकाशवत्। यथा प्रकाशः अस्ति चेत् अस्माभिः किञ्चन वस्तुनः ज्ञानं प्राप्यते, तद्वत् इन्द्रियाणि अपि वस्तु प्राप्य प्रकाशकारिणी, वस्तुना सह सम्बन्धं प्राप्य प्रकाशकारिणी ज्ञानं जनयन्ति। अथवा अन्यदनुमानं तैः क्रियते। चक्षुश्रोत्रे वस्तु प्राप्य प्रकाशकारिणी प्रकाशकारिणी। यतः अत्र द्विवचनमस्ति, चक्षुश्रोत्रे इत्यस्ति इत्यतः। बहिरिन्द्रियत्वात् त्वगादिवत्। अस्तु, भवतां पूर्वमुक्तमनुमानम् इन्द्रियाणि वस्तु प्रकाशकारिणी इति मास्तु, वयम् अन्यदनुमानं कुर्मः। चक्षुश्रोत्रे वस्तु प्राप्य प्रकाशकारिणी बहिरिन्द्रियत्वात् त्वगादिवत्। अत्र अस्मिन् अनुमाने कः पक्षः? चक्षुश्रोत्रे इति चक्षुश्रोत्रे पक्षरूपे स्तः। किं साध्यं? किमत्र? वस्तु प्राप्य प्रकाशकारित्वं, तदेव साध्यमत्र। पूर्वं यत् साध्यमासीत् अत्रापि तदेव साध्यम्। कः हेतुः? बहिरिन्द्रियत्वं हेतुः। अत्र पूर्वतन अनुमाने इन्द्रियाणि इत्युक्तम्। इन्द्रियाणि इति केवलम् उक्तं चेत् बहिरिन्द्रियं वा अन्तरिन्द्रियं वा इति किमपि स्वीकर्तुं शक्येत। अतः एतेन मीमांसकैः अन्यदेव अनुमानं कृतं। बहिरिन्द्रियत्वम् इति हेतुः दत्तः। बहिरिन्द्रियाणि यानि भवन्ति तान्येव स्वीकृतानि। अत्र अतः पक्षनिर्देशे किं द्रष्टुं शक्नुमः? चक्षुः श्रोत्रम् इति। चक्षुरिन्द्रियं श्रोत्रेन्द्रियम् इति स्पष्टमेव पक्षनिर्देशे स्वीकृतम्। चक्षुः अथवा श्रोत्रं वस्तु प्राप्य प्रकाशकारी। चक्षुरिन्द्रियं वस्तु प्राप्य घटं प्राप्य प्रकाशकारी ज्ञानं जनयति। कथं ज्ञानं जनयति? बहिरिन्द्रियत्वात्। चक्षुः इति बहिरिन्द्रियं। पूर्वं यदि वयं स्मरामः, आत्मा मनसा संयुज्यते इत्यादि प्रक्रिया उक्ता अस्ति। तथैव तया प्रक्रियया वस्तु प्राप्य प्रकाशं जनयन्ति, ज्ञानं जनयन्ति बहिरिन्द्रियत्वात्। किम् उदाहरणं? त्वगादिवत्। त्वगिन्द्रियवत्। किमर्थमत्र त्वगादिवत् इति दृष्टान्तः स्वीकृतः? सर्वदापि शास्त्रे दृष्टान्तः उभयवादिसम्मतः भवेत् इति उच्यते सामान्यतः। अत्र इदानीम् अनुमानं वा यत्किमपि क्रियते, अत्र अन्यस्य पक्षस्यापि यथा अङ्गीकारः स्यात् तदनुगुणम् अनुमानं करणीयम्। अतः दृष्टान्तः कीदृशः स्वीकरणीयः? उभयवादिसिद्धः भवेत् दृष्टान्तः। इदानीं मीमांसकानाम् अत्र पूर्वपक्षः अस्ति, नैयायिकानाम् अग्रे सिद्धान्तः भविष्यति। अतः अनुमानं करणीयं चेत् उभयवादिसिद्धं भवेत्। कीदृशम् उभयवादिसिद्धं? दृष्टान्तः उभयवादिसिद्धः भवेत्। नैयायिकानां मीमांसकानाम् द्वयोरपि
एतत् स्पष्टं स्यात्। त्वगादीनां वस्तुप्राप्यप्रकाशकारित्वम् उभयवादिसिद्धमेव। अतः एव एतैः द्वितीयम् एतदनुमानं कृतम्। केवलम् इन्द्रियाणि वस्तुप्राप्यप्रकाशकारिणी इत्युक्ते तत्र नैयायिकानां वा अथवा मीमांसकानाम् आक्षेपः आसीत्, आक्षेपः अभविष्यत्। किन्तु अस्मिन् अनुमाने चक्षुश्रोत्रे वस्तुप्राप्यप्रकाशकारिणी बहिरिन्द्रियत्वात् त्वगादिवत् इत्यत्र त्वगादिवत् इति यः दृष्टान्तः स्वीकृतः सः उभयवादिसम्मतः। त्वगादीनां प्राप्यकारित्वम् उभयवादिसम्मतमेव इति मीमांसकः कथयति। इतोपि सः अग्रे आक्षेपं करोति। भवद्भिः उक्तं खलु, कः नियमः उक्तः? नैयायिकानां नियमः। यदि तं नियमं वयं स्मरामः, न्यायमते किमुच्यते? येन इन्द्रियेण या व्यक्तिः गृह्यते तद्गता जातिः तदभावस्य तेनैव इन्द्रियेण गृह्यते। बहवः तर्कसङ्ग्रहं प्रायः पठितवन्तः स्मः एव। तर्कसङ्ग्रहे एषा पङ्क्तिरस्ति, न्यायमतस्य प्रसिद्धा विषा पङ्क्तिः। येन इन्द्रियेण या व्यक्तिः गृह्यते तद्गता जातिः तदभावश्च तेनैव इन्द्रियेण गृह्यते इति न्यायसिद्धान्तः। अत्र भवद्भिः किम् उक्तम्? येन इन्द्रियेण या व्यक्तिः इति नियमे तदभावोऽपि तेनैव इन्द्रियेण गृह्यते इति भवतां मतम्। किन्तु मीमांसकः वदति तदङ्गीकर्तुं न शक्यते। न च इन्द्रिय अभावयोः सम्बन्धोऽस्ति, इन्द्रियस्य अभावस्य सम्बन्धः अस्ति इति अङ्गीकर्तुं न शक्यते। अभावः सः न दृश्यते, नास्ति तत्र। अविद्यमानस्य इन्द्रियस्य अभावस्य कथं भवन्तः सम्बन्धं वक्तुं शक्नुवन्ति इति मीमांसकः आक्षेपति। न च इन्द्रिय अभावयोः सम्बन्धोऽस्ति, इन्द्रियस्य अभावस्य सम्बन्धः अस्ति इति कथं भवद्भिरुच्यते? अस्तु, किं भवतां तत्र मतं? कौ सम्बन्धौ स्तः? संयोगसमवायौ इति भवन्तः सम्बन्धद्वयं वदन्ति। संयोगः अस्ति, समवायः अस्ति। न च तौ तयोः स्तः। एतौ संयोगसमवायौ इन्द्रिय अभावयोः भवितुमर्हति इति अस्माभिः नाङ्गीक्रियते। मीमांसकैः संयोगसमवायसम्बन्धौ इन्द्रियाभावयोः भवतः इति नाङ्गीक्रियते। न च तौ तयोः स्तः। एतौ संयोगसमवायौ इन्द्रियाभावयोः न स्तः। किमर्थम्? भवतामेव नियमः अस्ति खलु, द्रव्ययोरेव संयोगः इति नियमात्। न्यायमतेपि एतत् स्वीक्रियते। संयोगः कयोः भवति? द्रव्ययोरेव संयोगः इति नियमः। भवतामपि सः नियमः अस्ति। अभावस्य च द्रव्यत्व अभावः। अभावः द्रव्यं न खलु, अभावस्य च द्रव्यत्व अभावः। अयुतसिद्धत्व अभावात् न समवायोऽपि। भवतां मतेपि अयुतसिद्धत्वमस्ति। तत्र इन्द्रियं वा अभावः वा तयोः सम्बन्धः वक्तव्यः, संयोगसमवायः इति सम्बन्धः वक्तव्यः। भवतां मते किमस्ति? समवायः कुत्र भवति? अयुतसिद्धत्वं चेत् समवायः भवति। गुणगुणिनोः क्रियाक्रियावतोः इति भवतां मते भवद्भिरपि उक्तमस्ति। इदानीं तत्र इन्द्रियस्य अभावस्य तथा अयुतसिद्धत्वं नास्ति, अतः समवायसम्बन्धः इति वक्तुं न शक्यते इति मीमांसकाः आक्षेपन्ति। तेषाम् आक्षेपः इतोपि न समाप्तः, बहु दीर्घः अस्ति तेषाम् आक्षेपः। विशेषणविशेष्यभावश्च सम्बन्धः एव न भवति इति ते वदन्ति। विशेषणविशेष्यभावः सम्बन्धः एव नास्ति इति वदन्ति। अत्र नैयायिकमते विशेषणविशेष्यभावः स्वीक्रियते अभावस्य प्रतिपादनाय। ते मीमांसकाः आक्षेपं कुर्वन्ति। भवद्भिः उच्यते खलु विशेषणविशेष्यभावः अस्ति इति, सः सम्बन्धः एव नास्ति इति वयं वदामः मीमांसकाः। किमर्थं तथा वदामः? भिन्न उभयाश्रित एकत्व अभावात्। विशेषणविशेष्यभावः भिन्नः अपि नास्ति, उभयाश्रितः अपि नास्ति, एकः अपि नास्ति। भवन्तः एव चिन्तयन्तु इति मीमांसकाः वदन्ति।
सम्बन्धः कीदृशः भवेत्? सम्बन्धो हि सम्बन्धिभ्यां भिन्नो भवति, तदाश्रितश्च एकश्च। भवन्तः एव चिन्तयन्तु, सम्बन्धः कीदृशः भवितुमर्हति? सम्बन्धिभ्यां भिन्नः भवति। सम्बन्धिनौ द्वौ भवतः, तयोः सम्बन्धः इति वदामः। सम्बन्धः ताभ्यां भिन्न एव भवति, तदाश्रितश्च, परस्पर आश्रितश्च भवति सम्बन्धः। एकश्च, सः सम्बन्धः एकः भवति। उदाहरणं पश्यामः। यथा भेरीदण्डयोः संयोगः। भेरी इति वाद्यं, प्रसिद्धं वाद्यमस्ति, तस्य दण्डस्य संयोगः भवति। यदा भेरी वादनं कश्चित् करोति तदा भेरी दण्डयोः संयोगः भवति, तदा शब्दः उत्पद्यते। इदानीं सम्बन्धः अस्माभिः निरूप्यते मीमांसकैः। भेरी दण्डयोः संयोगः अस्ति, सः भेरी दण्डसंयोगः इति यद् वयं वदामः, अयं संयोगः इति सम्बन्धः भवतामपि ज्ञातः एव। संयोगः इति प्रसिद्धः सम्बन्धः अस्ति नैयायिकमतेपि। सम्बन्धिभ्यां भिन्नः, भेरी अपेक्षया सः भिन्नः, दण्ड अपेक्षया सः भिन्नः। संयोगः इति यः अस्ति, यः पदार्थः संयोगः इति यः अस्ति, सः भेरीपि न दण्डोऽपि न, किन्तु तस्मात् भिन्नः, सम्बन्धिभ्यां भिन्नः। सम्बन्धी इत्यस्य कः अर्थः? सम्बन्धयुक्तः सम्बन्धी, सम्बन्धः अस्य अस्ति इति सम्बन्धी। भेरी अस्ति, दण्डः अस्ति, तयोः संयोगः अस्ति। अयं यः संयोगः, सः संयोगः भेरीपि न दण्डोऽपि न, तयोः द्वयोः भिन्नः कश्चन अन्यः भेरीदण्डयोः संयोगः भवति। इदं तु वयं प्रसिद्धम् उदाहरणम् इत्यतः अवगन्तुमपि शक्नुमः। स हि भेरीदण्डाभ्यां भिन्नः। अयं संयोगः भेरी अपेक्षया भिन्नः, दण्डापेक्षया भिन्नः, किन्तु तदुभयाश्रितः। तर्हि संयोगः कुत्र अस्ति इत्युक्ते, भेरीदण्डयोः संयोगः कुत्र अस्ति? भेर्यामपि अस्ति, दण्डेपि अस्ति, तदुभयाश्रितश्च। सः संयोगः उभयत्रापि आश्रितः। एकश्च, सः संयोगः एकः। किन्तु भवतां नैयायिकानां मते विशेषणविशेष्यभावः इति भवद्भिः उच्यते खलु। विशेषणविशेष्यभावः एवं वक्तुं न शक्यते एव। दण्डपुरुषयोः विशेषणविशेष्यभावः तथाभ्यां भिद्यते। अस्तु, भवताम् एव मते स्वीकुर्मः, नैयायिकानां मते एव विशेषणविशेष्यभावः भवतां मतेपि अत्र दण्डपुरुष इति विषये वयं भवतां कृते दर्शयामः। दण्डीपुरुषः इति उदाहरणं मीमांसकः स्वीकरोति। दण्डीपुरुषः इति उदाहरणं। दण्डीपुरुषः इत्यत्र विशेषणविशेष्यभावः अस्ति, सर्वेपि जानन्ति। दण्डविशिष्टः पुरुषः इति वक्तुं दण्डीपुरुषः इति उदाहरणं स्वीक्रियते। दण्डीपुरुषः इत्यस्य अर्थः कः? कश्चन पुरुषः अस्ति, सः दण्डं गृहीत्वा स्थितवान् अस्ति। यथा उदाहरणार्थं महाराजा कश्चिदस्ति, महाराजः अस्ति, तस्य आस्थानं, महाराजस्य आस्थाने कश्चन द्वारपालकः अस्ति। द्वारपालकः दूरे स्थितवान्, सः दण्डं गृहीत्वा स्थितवान् अस्ति। सः दण्डीपुरुषः इति उच्यते। दण्डविशिष्टः पुरुषः इति। भवतामत्र नैयायिकानां मते कथम् इति मीमांसकः दर्शयति। भवतां मतेपि दण्डीपुरुषः इति भवतामपि उदाहरणमस्ति। तत्र किं विशेषणं, किं विशेष्यं? दण्डः इति विशेषणं, पुरुषः इति विशेष्यम्। अतः एव दण्डीपुरुषः इति प्रयोगः अस्ति। भवतां यः विशेषणविशेष्यभावः अस्ति नैयायिकानाम्, अभावविषये सः भिन्न एव अस्ति, किन्तु भवतामेव मते दण्डविशिष्टपुरुषः अथवा दण्डीपुरुषः इत्युदाहरणे विशेषणविशेष्यभावः अस्ति खलु। सः विशेषणविशेष्यभावः न ताभ्यां भिद्यते। नैयायिकमतेपि
दण्डीपुरुषः इत्यत्र दण्डपुरुषयोः यः विशेषणविशेष्यभावः ताभ्यां भिन्नः नास्ति। अत्र दण्डीपुरुषः इत्यत्र विशेषणं किं? दण्डः विशेषणं, पुरुषः विशेष्यं। यथा अत्र भेरीदण्डसंयोगः इत्युक्तः तत्रापि संयोगः ताभ्यां भिन्नः नास्ति, तदाश्रितश्च अस्ति। अत्र भवतां मतेपि दण्डीपुरुष इत्युदाहरणे विशेषणविशेष्यभावः भिन्नः नास्ति। न हि दण्डस्य विशेषणत्वम् अर्थान्तरं नापि पुरुषस्य विशेष्यत्वम्। अस्तु, तर्हि अत्र विशेषणत्वं किम् इत्युक्ते दण्डस्य यत् विशेषणत्वं तद् अर्थान्तरं न, अन्यः कोऽपि पदार्थः नास्ति, विशेषणं दण्ड एव, नापि पुरुषस्य विशेष्यत्वं। विशेष्यत्वं किम्? अत्र पुरुष एव विशेष्यः, अन्यः कोऽपि तस्मात् अन्यः पदार्थः इति न उक्तम्। अत्रापि नैयायिकमतेपि दण्डः एव विशेषणं, पुरुष एव विशेष्यम्। अपि तु स्वरूपमेव, तत्तत् स्वरूपमेव, दण्डः एव विशेषणं, पुरुष एव विशेष्यम्। अभावस्यापि विशेष्यत्वात् विशेषणत्वाच्च। अभावमपि भवन्तः एवमेव स्वीकुर्वन्तु, स्वरूपमेव इति, विशेषणं विशेष्यं च भवति। अभावे वस्तुतः यदि चिन्तयामः कस्यचित् पदार्थस्य द्रव्याद्यन्यतमत्वस्य सम्भवः नास्ति। अभावे अन्यः कोऽपि पदार्थः द्रव्यात् अन्यतमः अस्ति इति वक्तुं न शक्यते। तस्मात् विशेषणत्वं कीदृशम् इति मीमांसकः वदति। भवद्भिरपि नैयायिकैः विशेषणत्वं कीदृशम् अङ्गीकरणीयम्? भावस्य स्वोपरक्तबुद्धिजनकत्वं यत् स्वरूपं तदेव विशेषणत्वं, न तु तदर्थान्तरम्। अतः मीमांसकः नैयायिकं प्रति वदति, भवद्भिः नैयायिकैः अपि विशेषणत्वं कीदृशं स्वीकरणीयं? मया उच्यते, शृण्वन्तु, एतादृशमेव स्वीकरणीयम्। कीदृशं विशेषणत्वं? तद् भावस्य स्वोपरक्तबुद्धिजनकत्वं यत् स्वरूपं तदेव विशेषणत्वम्। भावस्य, कस्यचिदपि भावपदार्थस्य स्वोपरक्तबुद्धिजनकत्वं, स्व उपरक्त स्वसम्बद्ध बुद्धिजनकत्वं यत् स्वरूपं, यद् विशिष्टबुद्धिजनकत्वं भवति तदेव विशेषणत्वं, न तु तदर्थान्तरम्, अन्यः कोऽपि पदार्थः इति स्वीकर्तुं न शक्यते इति मीमांसकः वदति। तावदेव उक्त्वा न स्थगयति मीमांसकः। एवं व्यापकत्वकारणत्वादयोऽपि ऊह्याः। भवतां मते उच्यते खलु, भवद्भिः नैयायिकैः व्यापकत्वम् इति उच्यते, कारणत्वम् इति उच्यते। अत्र मीमांसकः सर्वस्यापि अन्यथा व्याख्यानं करोति। शृण्वन्तु भवन्तः नैयायिकाः, व्यापकत्वमपि अथवा व्यापकत्वं कारणत्वमपि एवमेव व्याख्यातव्यम्। कीदृशं तर्हि व्यापकत्वम्? अग्निः व्यापिका इति वदामः खलु, अग्न्यादीनां व्यापकत्वं कीदृशम् अङ्गीकरणीयं नैयायिकैः? अत्र वदामः, शृण्वन्तु। स्वप्रतिबद्ध बुद्धिजनकत्व स्वरूपमेव व्यापकत्वम् इति मीमांसकः वदति। स्वप्रतिबद्ध बुद्धिजनकत्वं, जनकत्व स्वरूपम्, अग्न्यादीनां व्यापकत्वम् उभयवादिसम्मतमेव। अग्निः व्यापिका इति नैयायिकाः अपि अङ्गीकुर्वन्ति, मीमांसकाः अपि अङ्गीकुर्वन्ति। किन्तु मीमांसकाः व्यापकत्वस्य लक्षणम् अन्यथा वदन्ति। स्वप्रतिबद्ध बुद्धिजनकत्व स्वरूपमेव व्यापकत्वम् अज्ञातीनाम्। व्याप्य व्यापकभावः कयोः वक्तव्यः? तत्र अनिधूमयोः वक्तव्यः। व्यापकत्वं कस्य वक्तव्यम्? अग्नेः व्यापकत्वं वक्तव्यम्। स्वप्रतिबद्ध बुद्धिजनकत्व स्वरूपमेव व्यापकत्वम् इति मीमांसकः वदति। तर्हि कारणत्वं कीदृशम् इत्युक्ते मीमांसकः तदपि वदति। कारणत्वमपि कार्य अनुकृत अन्वय व्यतिरेक स्वरूपमेव तत्त्वादीनां। कारणं किं? प्रसिद्धं कारणमस्ति। कारणत्वं कस्य उच्यते? तन्तु इत्यादीनां कारणत्वम् उच्यते।
कारणत्वं कीदृशम् इत्युक्ते कार्य अनुकृत अन्वय व्यतिरेक स्वरूपमेव। एतत् लक्षणम् अस्माभिः आरम्भे एव किञ्चित् दृष्टमस्ति पूर्वपक्षरूपेण। कार्य अनुकृत अन्वय व्यतिरेक स्वरूपम्। कार्य अनुकृत कार्यात् पूर्वं कार्य अनुकृत तत् सहितम् अथवा सम्बद्धं यदस्ति कार्येण सह सम्बद्धम् अन्वय व्यतिरेक स्वरूपम्। कारणमस्ति चेत् कार्यमस्ति, कारणं नास्ति चेत् कार्यं नास्ति इति अन्वय व्यतिरेक स्वरूपमेव कारणत्वम् इति मीमांसकाः वदन्ति। तन्त्वादीनां कारणत्वं कीदृशं? कार्य अनुकृत अन्वय व्यतिरेक स्वरूपमेव। कारणत्व समानन्तरं कार्यम् उत्पन्नं, कार्य अनुकृतं तद् अन्वय व्यतिरेक स्वरूपम्। कारणमस्ति चेत् कार्यमस्ति, कारणं नास्ति चेत् कार्यं नास्ति इति अन्वय व्यतिरेक स्वरूपमेव कारणत्वम् इति मीमांसकाः। न तु अर्थान्तरम्। अर्थान्तरं न, अन्यः कोऽपि पदार्थः नास्ति। अत्र नैयायिकमते यदुक्तं कारणत्वस्य भिन्नं लक्षणम् उक्तं, व्यापकत्वस्य लक्षणम् अन्यदुक्तम्, एतत् सर्वं मीमांसकः नाङ्गीकरोति। अतः एकैकमपि अत्र निरूपयति सः। कारणत्वस्य लक्षणमपि अन्यथा वक्तुं शक्यते, कार्यानुकृत अन्वय व्यतिरेक स्वरूपमिति। व्यापकत्वमपि स्वप्रतिबद्ध बुद्धिजनकत्व स्वरूपमिति वक्तुं शक्यते। अभावस्यापि अभावः अपि व्यापकः कारणं सर्वमपि भवति खलु। अतः अभावस्य लक्षणमपि एवमेव स्वीकुर्मः। यत् व्यापकत्वम् अत्र लक्षणम् उक्तं, कारणत्वस्य लक्षणम् उक्तं, तदेव स्वीकुर्मः। अभावस्यापि का व्यापकत्वात् कारणत्वाच्च व्यापकत्वमपि अस्ति, कारणत्वमपि अस्ति। न हि अभावे सामान्यादि सम्भवः। अभावे अन्या जातिः उत्पद्यते इति अङ्गीकर्तुं न शक्यते इति मीमांसकः वदति। मीमांसकः तस्य पूर्वपक्षस्य उपसंहारं करोति। तदेवं विशेषणविशेष्यभावः न विशेषणविशेष्यस्वरूपाभ्यां भिन्नः। भवद्भिः नैयायिकैः उच्यते खलु विशेषणविशेष्यभावः इति। सः भिन्नः नास्ति, किन्तु तत् स्वरूपः एव, विशेषणविशेष्यस्वरूप एव सः। तदेवं विशेषणविशेष्यभावः न विशेषणविशेष्यस्वरूपाभ्यां भिन्नः। भिन्नः इति नास्ति, नापि उभयाश्रितः। उभयाश्रितः अपि न। विशेषणे विशेषणभावमात्रस्य सत्त्वात् विशेष्यभावस्य अभावात्। इतोपि सः कथयति, विशेषणं यदस्ति तस्मिन् विशेषणभावमात्रमस्ति। विशेषणभावः इति तैः स्वीक्रियते मीमांसकैः। विशेषण किमस्ति? विशेषणभावः अस्ति, नाम विशेषणमात्रमस्ति। विशेष्यभावः तत्र नास्ति, विशेष्यभावस्य अभावः। विशेष्ये तर्हि विशेष्यभावमात्रमस्ति, नाम विशेष्यमात्रमस्ति, विशेषणभावस्य अभावः। नापि एकः, एकः इति नास्ति। यथा संयोगः एकः इति तत्र पूर्वं दर्शितम्, अत्र तथा नास्ति अभावविषये। तर्हि कथं समासः भवद्भिः वक्तव्यः? तत्र मीमांसकः वदति, वयं द्वन्द्वं कुर्मः, द्वन्द्वसमासं कुर्मः। विशेषणञ्च विशेष्यञ्च तयोः भावः इति समासं कुर्मः। कश्चित् नियमः अस्ति, द्वन्द्वात् परं श्रूयमाणः शब्दः प्रत्येकम् अभिसम्बध्यते इति कश्चन नियमः अस्ति। यदा द्वयोः द्वन्द्वसमासं कुर्मः, अन्ते यः शब्दः श्रूयते सः प्रत्येकम् अभिसम्बध्यते इति कश्चन नियमः अस्ति। सम्बन्धं प्राप्नोति प्रत्येकं पदयोः। अत्र विशेषणभावः किम् उक्तं? तत्र विशेषणविशेष्यभावः इति उक्तं। तत्र द्वन्द्वसमासः, विशेषणञ्च विशेष्यञ्च इति द्वन्द्वसमासः। द्वन्द्वात् परं श्रूयमाणः भावशब्दः प्रत्येकम् अभिसम्बध्यते, प्रत्येकं सम्बन्धं प्राप्नोति, अभिसम्बध्यते। अतः विशेषणविशेष्यभावः इति पदे विशेषणञ्च विशेष्यञ्च
तयोः भावः इत्यर्थः न तत्र भावशब्दः प्रत्येकमपि सम्बध्यते विशेषणभावः विशेष्यभावः इति तथा वक्तव्यः अर्थः तथा च तदेव सः कथयति मीमांसकः तथा च विशेषणभावः विशेष्यभावश्च इति द्वौ वेतौ एकश्च हि सम्बन्धः विशेषणविशेष्यभावः इति एकः सम्बन्धः कीदृशः भवेत् अत्र नैयायिकस्य उपरि सः आक्षेपति पुनः एकश्च हि सम्बन्धः एकः एव भवेत् खलु संयोगः दर्शितः अस्माभिः संयोगः एकः एव तत्र द्वयं नास्ति भवताम् इदानीं मते कथं वक्तव्यं विशेषणभावः विशेष्यभावः इति द्वौ वक्तव्यं द्वौ चेत् सम्बन्धः न भवति एकस्य सम्बन्धः एकः एव भवेत् द्वयोर्मध्ये अतः भवद्भिर्यदुच्यते विशेषणविशेष्यभावः इति सः सम्बन्धः न तथैव पूर्वम् अस्माभिः व्याख्यातमेव मीमांसकैः व्याप्यव्यापकभावः अपि एवमेव सः भवद्भिः उक्तरीत्या अङ्गीकर्तुं न शक्यते किम् उक्तं तत्र मीमांसकैः किम् उक्तं व्यापकत्वं किं स्वीकरणीयं स्वप्रतिबद्धबुद्धिजनकत्वस्वरूपमेव व्यापकत्वं स्वीकरणीयम् एवं व्याप्यव्यापकभावादयोऽपि व्याप्यव्यापकत्वम् अभावत्वं सर्वमपि एवमेव सम्बन्धशब्दः सर्वत्र तदा नैयायिकः पृच्छेत् सम्बन्धशब्दः अस्ति खलु सर्वत्र व्याप्यव्यापकभाव सम्बन्धः इत्यादि सम्बन्धशब्दः अस्ति खलु कथं व्याख्यानं कुर्वन्ति तस्य इत्युक्ते उभयनिरूपणीयत्व साधर्मेण उपचारः सम्बन्धशब्दः अस्ति तत्र उपचारः एव कीदृशः उपचारः उभयनिरूपणीयत्व साधर्मेण उभयं निरूपणीयं व्याप्यव्यापकभावः व्याप्यं निरूपणीयं व्यापकं निरूपणीयं तत्र निरूपणीयमस्ति निरूपणीयत्व साधर्म्यमस्ति इत्यतः उपचारः क्रियते स्वतः सम्बन्धः इति नास्ति सम्बन्धः इति उपचारः क्रियते तथा च असम्बद्धस्य अभावस्य इन्द्रियेण ग्रहणं न सम्भवति अभावः यः उक्तः भवतां नैयायिकानां मते सः असम्बद्धः तस्य सम्बन्धः नास्ति तादृशस्य इन्द्रियेण ग्रहणं कथं भवति भवन्तः एव वदन्तु इति मीमांसकाः पूर्वपक्षं कुर्वन्ति तत्र नैयायिकः एवं समाधानं वदति सत्यं भवद्भिः सर्वम् उक्तं सत्यं किन्तु भावावच्छिन्नत्वाद् व्याप्तेः भावं प्रकाशयति इन्द्रियं प्राप्तमेव प्रकाशयति व्याप्तिः कीदृशी भवति भावावच्छिन्ना भवति भावपदार्थसम्बद्धा भवति तत् सत्यम् अस्माभिः तत् अङ्गीक्रियते व्याप्तिः कीदृशी भवति वह्निधूमयोः व्याप्तिः अस्ति सा व्याप्तिः भावावच्छिन्ना भावपदार्थसम्बद्धा भावं प्रकाशयति इन्द्रियं भावपदार्थस्य प्रकाशकारी यदस्ति इन्द्रियं तद् प्राप्तमेव प्रकाशयति यत् पुरतः दृश्यते तदेव प्रकाशयति तत् सत्यम् अस्माभिः तद् अङ्गीक्रियते न तु अभावमपि अभावं न प्रकाशयति इन्द्रियं किन्तु नैयायिकमते कथमस्ति अभावं प्रकाशयति इन्द्रियं विशेषणविशेष्यभावमुखेनैव इति सिद्धान्तः अभावस्य प्रत्यक्षं भवति नैयायिकमते स एव अस्माकं सिद्धान्तः किन्तु सः सिद्धान्तः कथम् उच्यते अत्र विशेषणविशेष्यभावमुखेनैव इति भवतां मीमांसकानां यः आक्षेपः आसीत् तस्य समाधानम् एवम् उच्यते अस्माकं मतेपि भावपदार्थस्य प्रकाशकाले इन्द्रियं प्राप्तमेव प्रकाशयति तत् सत्यम् इदानीं चक्षुरिन्द्रियं वा श्रोत्रेन्द्रियं वा यद् इदानीं दृश्यते अथवा श्रूयते भावपदार्थस्य ज्ञानं भवति प्राप्तमेव प्रकाशयति यद् पुरतः दृश्यते अथवा श्रूयते तदेव प्रकाशयति अविद्यमानं न अभावं न प्रकाशयति किं न प्रकाशयति इन्द्रियं न प्रकाशयति किन्तु अभावस्य प्रत्यक्षं भवत्येव नैयायिकमते कथं तत्र प्रकाशः भवति अभावं प्रकाशयति इन्द्रियं
यदिन्द्रियम् अभावं प्रकाशयति कथं प्रकाशयति इत्युक्ते विशेषणविशेष्यभावमुखेनैव विशेषणविशेष्यभावद्वारा एव इन्द्रियमेव अभावं प्रकाशयति इति अस्माकं सिद्धान्तः। असम्बद्ध अभावग्रहे अतिप्रसङ्गदोषः तु विशेषणतया एव निरस्तः। अत्र असम्बद्ध अभावग्रहे इदानीम् अभावस्य ग्रहः नाम ज्ञानं भवितव्यम्। असम्बद्ध अभावग्रहे यदि तत्र सम्बन्धः नास्ति अभावस्य अतिप्रसङ्गदोषः भवति, अतिव्याप्तिः भवति। सा अतिव्याप्तिः न्यायमते कथं निरस्ता? विशेषणतया एव निरस्तः। अत्र आङ्ग्लव्याख्याने यदि वयं पश्यामः अत्र तैः स्पष्टम् उक्तमस्ति। पूर्वं तत्र निरूपणावसरे एतेषु पुटेषु पूर्वमेव तद् व्याख्यातमस्ति। तदेव अत्र ते कथयन्ति। असम्बद्ध अभावग्रहे अतिप्रसङ्गदोषस्तु अभावः यदा न गृह्यते, सम्बन्धरहितः अभावः गृह्यते इति वयं वदामः, तत्र अतिव्याप्तिदोषः भवति। विशेषणतया एव निरस्तः। तत्र विशेषणता इति कश्चन विषयः स्वीकृतः। तद्वारा एव अतिप्रसङ्गस्य नाम अतिव्याप्तेः दोषः निवारितः। किन्तु अयं दोषः समश्च परमते, भवतां मीमांसकानां मतेपि अयं दोषः अस्ति एव। अतः एषः दोषः अस्ति इति भवन्तः अस्माकम् उपरि नैयायिकानाम् उपरि आक्षेपं कर्तुं न शक्नुवन्ति। समश्च परमते, भवतां मतेपि अयं दोषः अस्ति। अतः दोषः अस्ति, भवतां मतेपि दोषः अस्ति इत्यतः सः दोषः अस्ति इति अस्माकम् उपरि आक्षेपं कर्तुं भवन्तः न अर्हन्ति इति नैयायिकः सिद्धान्तम् एवं प्रतिपादयति। अत्र आङ्ग्ले वयं द्रष्टुं शक्नुमः। विशेषणता इति तत्र सम्बन्धः तेन दर्शितः अस्ति। अतः असम्बद्ध अभावग्रहस्य विषये अतिव्याप्तिदोषः नास्ति। भवतां मतेपि अयं दोषः अस्ति एव इति नैयायिकः सिद्धान्तं प्रतिपादयति। तदनन्तरं सः नैयायिकः प्रामाण्यवादः इति विषयं स्वीकरोति। प्रामाण्यवादः इति अयं भागः यः अस्ति, किञ्चित् तस्य अवधानपूर्वकं श्रवणम् अपेक्षते। अग्रिमकक्षायामेव एतं विषयं स्वीकुर्मः। अत्र उक्तेषु विषयेषु कोऽपि सन्देहः अस्ति चेत् प्रष्टुमर्हन्ति। सन्देहः प्रायः द्विधा भवति। सर्वम् अवगतं चेदपि सन्देहः न भवति, किमपि नावगतं चेदपि सन्देहः न भवति। अतः द्वितीयः एव पक्षः अस्ति इति चिन्तयामि। प्रामाण्यवादः किञ्चिदिव क्लिष्टः अस्ति। अतः तत्र यदि अद्य तस्य आरम्भः क्रियते किञ्चित् अवगमने क्लेशः स्यात्, अर्धार्धं भवति। अग्रिमा कक्षा सोमवासरे भविष्यति। अद्यतनकक्षाम् अत्र उपसंहरामः। बालोऽपि यो न्यायनये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेषा। सर्वेभ्यः धन्यवादः। शुभदिनम्।